सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। पंचविंशतितमस्य श्लोकस्य सम्बन्धः अत्राह प्रत्यक्षेणात्मनः कर्मकर्तृत्वाभ्युपगमे तत्पादोपजीविना अनुमानेन प्रत्यक्षोत्सारणम् अयुक्तम् इति चोद्यं तन्निराकरणाय प्रत्यक्षोपन्यासः। पूर्वं द्वाविंशे त्रयोविंशे च श्लोके अहंकारादीनाम् अनात्मधर्मत्वं प्रतिपादितम्। कुतः? तेषां कर्मत्वेनोपलभ्यत्वात्। ते आत्मनः कर्मत्वेनोपलभ्यन्ते, तस्मात् तेषाम् आत्मधर्मत्वं न भवितुमर्हति इत्येतत् प्रतिपादितमासीत्। तत्र मीमांसकः प्रत्यवतिष्ठते। मीमांसको ब्रूते ममकारादयः अनात्मधर्माः सन्तु नाम, किन्तु अहंकारः अनात्मधर्मो न भवितुमर्हति। कुतः इति चेत् न मीमांसकः एवं प्रत्यवतिष्ठते। आत्मनः कर्तृत्वे सत्यपि अहं प्रत्ययस्य कर्मत्वं वर्तते इति। यद्यपि अन्येषां प्रत्ययानाम् आत्मनः कर्मत्वं नास्ति, तथापि अहम् इत्यस्य प्रत्ययस्य कर्मत्वम् आत्मनो वर्तते। कर्तृत्वम् अपि वर्तते, कर्मत्वम् अपि वर्तते। आत्मा कर्ता अपि भवति, कर्म अपि भवति इति कृत्वा कर्मत्वेनोपलभ्यत्वात् आत्मनः न कर्मत्वेनोपलभ्यत्वात् तेषाम् आत्मधर्मत्वं नास्ति इत्येतन्न सिद्ध्यति इति मीमांसकस्य अभिप्रायः। तदेवोक्तं चतुर्विंशतितमे श्लोके। तत्र सम्बन्धः एकस्यात्मनः कर्तृभावः सर्वथा नोपपद्यते इति श्रुत्वा मीमांसकः प्रत्यवतिष्ठते। एकस्यैवात्मनः कर्तृत्वं कर्मत्वम् अपि युगपत् न सम्भवति इति श्रुत्वा मीमांसको ब्रूते अहं प्रत्ययग्राह्यत्वात् ग्राहकः आत्मा इति। आत्मा अहं प्रत्ययस्य ग्राह्योऽपि भवति, ग्राहकोऽपि भवति। तस्मात् कर्ता सन्नपि आत्मा कर्म भवति। यदि आत्मा कर्म भवति तर्हि आत्मनः गुणाः अपि कर्माणि भवितुमर्हन्ति। तस्मात् कर्मत्वेनोपलभ्यत्वात् आत्मधर्माः न भवन्ति इति अनुमानं न साधु इति मीमांसकस्य अभिप्रायः। तत्र सिद्धान्ती ब्रूते यत्कर्मको हि यो भावो नासौ तत्कर्तृको यतः घटप्रत्ययवत्तस्मान्नाहं स्याद्द्रष्टकर्मकः इति। अत्र सिद्धान्ती किंचन अनुमानं प्रदर्शयति। यतः यः भावः यत्कर्मकः भवति
असौ तत्कर्तृको न भवति। इत्युक्ते एकस्यैव वस्तुनः एकस्याः क्रियायाः कर्तृत्वं कर्मत्वं च युगपद् भवितुमर्हति इत्यभिप्रायः। तत्र दृष्टान्तः घटप्रत्ययवत्। तस्मात् अहं प्रत्ययः द्रष्टृकर्मकः न स्यात् इति सिद्धान्ति मीमांसकस्य मतम् आक्षेपं निराकरोति। अत्र अनेन श्लोकेन किञ्चित् अनुमानं सूचितं भवति। तत् किमिति चेत् आत्मा कर्म न भवति, आत्मा अहं प्रत्ययस्य कर्म न भवति। कुतः? कर्तृत्वात्। कर्तृत्वात्। तत्र दृष्टान्तः घटप्रत्ययवत् इति। घटप्रत्यये आत्मनः कर्तृत्वं वर्तते। घटप्रत्ययस्य कर्ता कः? अहं घटं जानामि इत्यस्य प्रत्ययस्य कर्ता आत्मा भवति, किन्तु कर्म आत्मा न भवति इत्येतत् घटप्रत्यये सिद्धं वर्तते। तस्मात् घटप्रत्ययं दृष्टान्तत्वेनोपादाय इदमनुमानं भवति। तत्र पूर्वपक्षी भूयोपि आक्षिपति। अत्राह प्रत्यक्षेणात्मनः कर्मकर्तृत्वाभ्युपगमे तत्पादोपजीविना अनुमानेन प्रत्यक्षोत्सारणम् अयुक्तम् इति चोद्यम्। इदं पूर्वपक्षिणः चोद्यं। प्रत्यक्षेण आत्मनः कर्मकर्तृत्वम् अनुभूयते। तत्कथमित्युक्ते मामहं जानामि इत्यस्माकं प्रत्ययो भवति। अस्य प्रत्ययस्य कर्ता अपि अहम् आत्मा एव, कर्म अपि आत्मा एव इति कृत्वा एकस्यैव प्रत्ययस्य कर्तृत्वं कर्मत्वं च आत्मनः युगपत् भवति इत्येतत् प्रत्यक्षेणानुभूयते। एवं सति यत् प्रत्यक्षेण सिद्धं भवति आत्मनः कर्मकर्तृत्वं, यत् प्रत्यक्षेण सिद्धं भवति तत् दुर्बलेन, प्रत्यक्षापेक्षया दुर्बलेन अनुमानेन तस्य निरासः न संभवति इति चोद्यम्। पूर्वपक्षिणः आक्षेपः अयम्। तन्निराकरणाय प्रत्यक्षोपन्यासः। तस्य पूर्वपक्षिणः आक्षेपस्य निरासार्थं सिद्धान्ती प्रत्यक्षोपन्यासं करोति। इत्युक्ते प्रत्यक्षान्तरं उपस्थापयति, प्रदर्शयति, येन प्रत्यक्षेण पूर्वपक्षिणा अभिप्रेतं प्रत्यक्षं बाध्यते। तादृशं प्रत्यक्षं सिद्धान्ती प्रदर्शयति। श्लोकं पठामः। यत्र यो दृश्यते द्रष्टा तस्यैवासौ गुणो न तु द्रष्टृस्थं दृश्यतां यस्मात् नैवेयाद्द्रष्टृबोधवत्। अस्यान्वयः द्रष्टा यः न द्रष्ट्रा इति तृतीया विभक्तिः। यः यत्र दृश्यते असौ
तस्य एव गुणः भवेत् विरामः। असौ द्रष्टुः गुणः न भवेत् विरामः। यस्मात् द्रष्टृस्थं दृश्यतां न इयात् एव विरामः। द्रष्टृबोधवत् विरामः। द्रष्टा प्रमात्रा यह गुणः यह धर्मः यत्र दृश्यते इत्युक्ते यस्मिन् धर्मिणि दृश्यते असौ गुणः सः गुणः तस्य एव गुणः भवेत्। तस्य धर्मिणः एव तस्य गुणिनः एव गुणो भवेत्। इत्युक्ते यस्मिन् गुणिनि यः गुणो दृश्यते सः गुणः तस्य एव गुणिनः गुणो भवेत्। यथा मया द्रष्ट्रा अस्मिन् पुस्तके रक्तवर्णः दृश्यते इत्युक्ते रक्तवर्णः रक्तिमारूपः यः गुणो वर्तते सः गुणः कस्य भवेत्? मम भवेद्वा इति चेत् मम न भवितुमर्हति। असौ गुणः पुस्तकस्यैव भवितुमर्हति। अस्य गुणस्य आश्रयः पुस्तकमेव भवितुमर्हति, न तु मम। कुतः इति चेत् मया अयं गुणः दृश्यते, रक्तिमाख्यः अयं गुणः मया दृश्यते। कुत्र दृश्यते? पुस्तके दृश्यते, न तु मयि। इति कृत्वा अयं गुणः पुस्तकस्यैव भवितुमर्हति, न तु मम। असौ द्रष्टुः गुणः न भवेत्। द्रष्ट्रा यः गुणः दृश्यते सः गुणः द्रष्टुः गुणो न भवितुमर्हति। कुतः? यस्मात् द्रष्टृस्थं दृश्यतां न इयात् एव। यस्मात् द्रष्टृस्थं यत् द्रष्टरि वर्तते, यत्किंचित् द्रष्टरि वर्तते तत् दृश्यतां न इयादेव। दृश्यतां न प्राप्नोति, दृश्यतां न इयात्। इयात् इत्युक्ते न प्राप्नोति इत्यर्थः, न प्राप्नुयात् इत्यर्थः। यः धर्मः द्रष्टरि वर्तते तादृशः धर्मः दृश्यतां न प्राप्नोति। कुतः? द्रष्टृबोधवत्। तत्र दृष्टान्तः द्रष्टृबोधवत् इति। यथा द्रष्टर्यः बोधो वर्तते, द्रष्टर्यचैतन्यं वर्तते तत् दृश्यतां न प्राप्नोति। तथैव द्रष्टरि यदि किंचित् गुणो वर्तते, कश्चित् गुणो वर्तते, तर्हि सः गुणः दृश्यतां न प्राप्तुमर्हति इत्यभिप्रायः। अत्र द्वितीयार्धे किंचित् अनुमानं सूचितं भवति। अहंकारादयः द्रष्टृगुणाः न भवन्ति। अहंकारादयः द्रष्टृधर्माः न भवन्ति। कुतः? दृश्यत्वात्।
दृश्यत्वात् अत्र अन्वयदृष्टान्तो नास्ति, व्यतिरेकदृष्टान्तो वर्तते। यन्नैवं तन्नैवम् अन्वयदृष्टान्तोऽपि वक्तुं शक्यते। अन्वयदृष्टान्तः ग्रन्थस्थं रूपं, पुस्तकस्थं रूपम् अथवा घटरूपवत् इत्यन्वयदृष्टान्तः। व्यतिरेकदृष्टान्तः कः इति चेत् द्रष्टृबोधः, द्रष्टुः स्वरूपभूतः यः बोधो वर्तते, यच्चैतन्यं वर्तते, तच्चैतन्यं व्यतिरेकदृष्टान्तः। अत्र व्याख्यानं चन्द्रिकायां पठामः। ननु मामहं जानामि इति आत्मनः अहं प्रत्ययं प्रति कर्तृत्वकर्मत्रयोः प्रत्यक्षानुभवात् तत्कर्मत्वनिराकरणानुमानं कालात्ययापदिष्टम् इति शङ्कते अत्रेति। ननु मामहं जानामि इति आत्मनः अहं प्रत्ययं प्रति कर्तृत्वकर्मत्रयोः प्रत्यक्षानुभवात्। अहं प्रत्ययं प्रति कर्तृत्वस्य कर्मत्वस्य च अनुभवो वर्तते। कथं? मामहं जानामि इति। अयं प्रत्यक्षः, प्रत्यक्षोऽनुभवः। तस्मात् कर्मत्वनिराकरणानुमानं कालात्ययापदिष्टम्। कर्मत्वनिराकरण अनुमानं यत् सिद्धान्तिना प्रदर्शितमासीत् पूर्वस्मिन् श्लोके, आत्मा कर्म न भवति इति अनुमानं, तदनुमानं कालात्ययापदिष्टम्। कालात्ययापदिष्टम् इत्युक्ते बाधितम् इत्यर्थः। तत्र पञ्चहेत्वाभासाः सन्ति खलु, सव्यभिचारविरुद्धसत्प्रतिपक्षासिद्धबाधिताः इति। तेषु बाधितम् इत्यस्यैव अपरं नाम कालात्ययापदिष्टम् इति। इदमनुमानं सिद्धान्तिना यदनुमानं प्रदर्शितं तत्कालात्ययापदिष्टम् इत्युक्ते प्रत्यक्षेण बाधितम् इति शङ्कते। अत्राह इति, अत्राह इति मूले अत्राह प्रत्यक्षेणात्मनः कर्मकर्तृत्वाभ्युपगमे तत्पादोपजीविनानुमानेन प्रत्यक्षोत्सारणम् अयुक्तमिति चोद्यम् इति। तन्निराकरणाय प्रत्यक्षोपन्यासः इति। व्याख्यानम् अहमित्यत्र अन्तःकरणस्य प्रत्यगात्मदृश्यत्वात् अहं प्रत्ययस्यापि तद्गतत्वेन उपलभ्यमानस्य तद्धर्मत्वमेव युक्तम्। अहम् इत्यत्र अहम् इति यः अनुभवो वर्तते तत्र अन्तःकरणस्य प्रत्यगात्मदृश्यत्वात्। अन्तःकरणं प्रत्यगात्मनः दृश्यं भवति। अहम् इत्यत्र किं किं भासते इति चेत्, अहम् इत्यनुभवे वस्तुतः अन्तःकरणम् अपि भासते। अन्तःकरणमेव प्रामुख्येन भासते इति कृत्वा अन्तःकरणस्य अहमित्यत्र यद् अन्तःकरणं भासते तस्य अन्तःकरणस्य प्रत्यगात्मदृश्यत्वात् तदन्तःकरणं प्रत्यगात्मनः दृश्यं भवति। तस्मात् अहं प्रत्ययस्यापि तद्गतत्वेन उपलभ्यमानस्य अहं प्रत्ययः अपि तद्गतत्वेन इत्युक्ते
ಅಂತಃಕರಣಗತತ್ವೇನ ಏವ ಉಪಲಭ್ಯತೆ. ಯದಾ ಅಹಂ ಇತಿ ಪ್ರತೀತಿರ್ಭವತಿ ತದಾ ಸಾ ಪ್ರತೀತಿಃ ಕದಾ ಕುತ್ರ ಭವತಿ ತಸ್ಯಾಹ ಪ್ರತೀತೇರಾಶ್ರಯಃ ಕಃ ಇತಿ ಚೇತ್ ಅಂತಃಕರಣಂ ಏವ. ಅಂತಃಕರಣೇ ಏವ ಅಹಂ ಇತಿ ಪ್ರತೀತಿರ್ಭವತಿ ಇತ್ಯುಕ್ತೆ ಯದಾ ಅಹಂ ಇತಿ ವದಾಮಃ ತದಾ ತತ್ರ ಅಂತಃಕರಣಂ ದೃಶ್ಯತ್ವೇನೋಪಲಭ್ಯತೆ. ತತ್ರೈವ ಅಹಂ ಇತಿ ಪ್ರತೀತಿರಪಿ ಉಪಲಭ್ಯತೆ. ತಸ್ಮಾತ್ ತಸ್ಯ ಅಹಂ ಪ್ರತ್ಯಯಸ್ಯ ತದ್ಧರ್ಮತ್ವಮೇವ ಯುಕ್ತಂ. ತದ್ಧರ್ಮತ್ವಂ ಇತ್ಯುಕ್ತೆ ಅಂತಃಕರಣಧರ್ಮತ್ವಮೇವ ಯುಕ್ತಂ. ದ್ರಷ್ಟಾತ್ಮತ್ವಗತೆ ತು ದ್ರಷ್ಟಾತ್ಮಗತತ್ವೇ ದೃಶ್ಯತ್ವಾನುಪಪತ್ತೇಃ. ಯದಿ ಅಹಂ ಪ್ರತ್ಯಯಃ ದ್ರಷ್ಟಾತ್ಮಗತೋ ಭವತಿ, ಅಹಂ ಪ್ರತ್ಯಯಸ್ಯ ಆಶ್ರಯಃ ಯದಿ ದ್ರಷ್ಟಾ ಆತ್ಮಾ ಭವತಿ ಚೇತ್ ತರ್ಹಿ ದೃಶ್ಯತ್ವಾನುಪಪತ್ತಿಃ ಸ್ಯಾತ್. ಅಹಂ ಪ್ರತ್ಯಯಸ್ಯ ದೃಶ್ಯತ್ವಂ ಏವ ನ ಸ್ಯಾತ್. ತಸ್ಮಾತ್ ಅಂತಃಕರಣಂ ಏವ ಅಹಂ ಪ್ರತ್ಯಯ ಸಾಕ್ಷಿಣಾ ದೃಶ್ಯತೆ. ತಸ್ಮಾತ್ ಅಂತಃಕರಣಂ ಏವ ಅಹಂ ಪ್ರತ್ಯಯ ಸಾಕ್ಷಿಣಾ ದೃಶ್ಯತೆ ಇತ್ಯನುಭವಃ. ಅಹಂ ಪ್ರತ್ಯಯಸ್ಯ ಸಾಕ್ಷಿಣ ಆತ್ಮನ ಕಿಂ ದೃಶ್ಯತೆ? ಆತ್ಮಾ ದೃಶ್ಯತೆ ವಾ ಇತಿ ಚೇತ್ ಆತ್ಮಾ ನ ದೃಶ್ಯತೆ. ಕಿಂತು ಅಹಂ ಪ್ರತ್ಯಯಸ್ಯ ಆಶ್ರಯಭೂತಂ ಅಂತಃಕರಣಂ ಆತ್ಮನಾ ದೃಶ್ಯತೆ. ಅಂಧಂ ತಮಃ ತಮಸಾ ಆವೃತೋ ವರ್ತತೆ ಸರ್ವಂ ತಮಸಾ ಆವೃತಂ ವರ್ತತೆ ಇತಿ ಕೃತ್ವಾ ಕಿಂಚಿದಪಿ ನ ದೃಶ್ಯತೆ. ತಸ್ಮಾದ್ ಅಂತಃಕರಣಮೇವ ಅಹಂ ಪ್ರತ್ಯಯ ಸಾಕ್ಷಿಣಾ ದೃಶ್ಯತೆ ಇತ್ಯನುಭವಃ. ತಸ್ಮಾತ್ ಅಂತಃಕರಣಂ ಏವ ಅಹಂ ಪ್ರತ್ಯಯ ಸಾಕ್ಷಿಣಾ ದೃಶ್ಯತೆ ಇತ್ಯನುಭವಃ. ಯಹ ಅನುಭವೋ ವರ್ತತೆ ಪೂರ್ವಪಕ್ಷಿಣಾ ಯಹ ಯತ್ ಪ್ರತ್ಯಕ್ಷಂ ಪ್ರದರ್ಶಿತಂ ಮಾಮಹಂ ಜಾನಾಮೀತಿ ತತ್ರ ವಸ್ತುತಃ ಮಾಂ ಇತಿ ಕರ್ಮತ್ವೇನ ಕಿಂ ದೃಶ್ಯತೆ ಇತಿ ಚೇತ್
तत्र आत्मा न दृश्यते, कर्मत्वेन तत्र अंतःकरणम् एव साक्षिणा दृश्यते इत्यभिप्रायः। माम् इति यः अंशः सः वस्तुतः अंतःकरणमेव, न तु आत्मा इत्यभिप्रायः। इत्यनुभवः न तु आत्मा, आत्मा न दृश्यते, तत्र अंतःकरणम् एव दृश्यते। मामहं जानामीत्यनुभवस्य अंतःकरणविशिष्टविषयत्वात्, मामहं जानामि इति यः अनुभवो वर्तते सः अनुभवः अंतःकरणविशिष्टविषयः, केवलात्मविषयत्वाभावात् तस्य केवलात्मविषयत्वं नास्ति इत्यभिप्रेत्य परिहरति, इत्यभिप्रेत्य परिहरति सिद्धान्ति। तन्निराकरणाय इति, तन्निराकरणाय प्रत्यक्षोपन्यासः। अत्र किं क्रियते इति चेत् प्रत्यक्षस्य निरासार्थं प्रत्यक्षान्तरं नोपस्थाप्यते वस्तुतः, किन्तु तत् प्रत्यक्षम् एव उपन्यस्यते। तस्मिन् प्रत्यक्षे वस्तुतः किं प्रत्यक्षम् इत्येतत् प्रदर्श्यते। यत् प्रत्यक्षेण अनुभूयते तदेव पर्यालोच्य तत्र वस्तुतः किं प्रत्यक्षं भवति इत्येतत् प्रदर्श्यते। वस्तुतस्तत्र आत्मा कर्मत्वेन न भासते, किन्तु अंतःकरणमेव कर्मत्वेन भासते। तस्मात् अहं प्रत्ययः अंतःकरणस्यैव धर्मः इत्यभिप्रायः। यत्र अंतःकरणे यः अहं प्रत्ययः द्रष्ट्रा साक्षिणा दृश्यते। अत्र श्लोकस्य व्याख्यानमिदं। यत्र अंतःकरणे, तत्र यत्र इत्यस्ति मूले, यत्र इत्युक्ते अंतःकरणे, यस्मिन् अंतःकरणे यः अहं प्रत्ययः, यः इत्युक्ते यः यच्छब्देन अहं प्रत्ययो निर्दिश्यते। द्रष्ट्रा साक्षिणा दृश्यते, तस्यैव अंतःकरणस्य अहं प्रत्ययः धर्मः। सः अहं प्रत्ययः तस्य अंतःकरणस्य एव धर्मः भवति। द्रष्टुः दृश्यत्वात्, द्रष्टृस्थत्वे कुतः अंतःकरणस्यैव धर्मो भवति इति चेत् द्रष्टुः दृश्यत्वात्, अहं प्रत्ययस्यापि दृश्यत्वात्, तत्र अहं प्रत्ययस्य अंतःकरणस्यैव धर्म, अहं प्रत्ययः अंतःकरणस्य एव धर्म भवितुं युक्तो भवति इति वक्तुं युक्तं भवति। द्रष्टृदृश्यत्वात्, द्रष्टुः दृश्यत्वात्, द्रष्टृस्थत्वे द्रष्टृदृश्यत्वायोगात्, यदि अहं प्रत्ययः द्रष्टृस्थः स्यात्, द्रष्टृधर्मः स्यात्, तर्हि द्रष्टृदृश्यत्वायोगात् तस्य द्रष्टृदृश्यत्वं न भवति। तस्मात् अंतःकरणधर्म एव असौ अहं प्रत्ययः इत्यर्थः। तस्मात् असौ अहं प्रत्ययः द्रष्टुः धर्म न भवति, किन्तु दृश्यस्य अंतःकरणस्यैव धर्मो भवति इत्यभिप्रायः। तत्र पूर्वपक्षिणा यत् प्रत्यक्षं प्रदर्शितं तत् प्रत्यक्षम् आत्मनः कर्मत्वे प्रमाणं न भवति, किन्तु तत्रापि प्रत्यक्षे किं कर्म भवति इति चेत्
अंतःकरणम् एव कर्म भवति, अपि च अहं प्रत्ययोपि अंतःकरणाश्रितमेव तस्मिन् प्रत्यक्षे प्रतीयते इति कृत्वा तदनुमानम् तत्प्रत्यक्षम् अस्मनुक्तस्य अनुमानस्य बाधने समर्थं न भवति इत्यभिप्रायः। तत्प्रत्यक्षम् अस्मदुक्तस्य अनुमानस्य विरोधि न भवति। तस्मात् अस्माभिर्यदनुमानं प्रदर्शितं तत्कालात्ययापदिष्टं न भवति, तद्बाधितं न भवति इत्यभिप्रायः। अग्रिमस्य श्लोकस्य सम्बन्धः प्रत्यक्षेणैव भवदभिमतस्य प्रत्यक्षस्य आभासीकृतत्वात् सुस्थमेवानुमानम् अतः तदेव प्रक्रियते तत्र च विकल्पदूषणाभिधानम् नात्मना न तदंशेन गुणस्वस्थोऽवगम्यते अभिन्नत्वात् समत्वाच्च निरंशत्वादकर्मतः। प्रत्यक्षेणैव भवदभिमतस्य प्रत्यक्षस्य आभासीकृतत्वात् पूर्वपक्षिणा अनुमानस्य बाधकं यत् प्रत्यक्षम् अभिमतम् आसीत् तस्य प्रत्यक्षस्य प्रत्यक्षेणैव आभासीकृतत्वात् तत्प्रत्यक्षं प्रत्यक्षेणैव बाधितं भवति, आभासीकृतं भवति इत्युक्ते तस्मिन्नेव प्रत्यक्षे मामहं जानामीति प्रत्यक्षे पर्यालोच्यमाने सति तदेव प्रत्यक्षम् आत्मनः कर्मत्वे प्रमाणं न भवति इत्येतत् सिद्धं। तस्मात् सुस्थमेवानुमानम् अस्माकं पूर्वोक्तमनुमानं बाधितं न भवति, तत्सुस्थमेव तिष्ठति। तदनुमानं साधु एव तिष्ठति, प्रामाणिकमेव तिष्ठति। अतः तदेव प्रक्रियते। तदेव प्रक्रियते इत्युक्ते प्रकारान्तरेण पुनः साध्यते। यदस्माभिः पूर्वमुक्तं तदेव प्रकारान्तरेण पुनः साध्यते। तत्र व्याख्यानम् आत्मना उपलभ्यस्य अहङ्कारस्य आत्मधर्मत्वम् अनुपपन्नम् इति प्रकारान्तरेण पुनः साध्यते इत्यर्थः। तदेव इत्युक्ते किं? तदेव इत्युक्ते यत् पूर्वमुक्तम् आत्मना उपलभ्यस्य अहङ्कारस्य, अहङ्कारः आत्मना उपलभ्यते, तस्य अहङ्कारस्य आत्मधर्मत्वम् अनुपपन्नम्। सः अहङ्कारः आत्मधर्मो न भवति इत्येतत् पूर्वम् एकेन अनुमानेन साधितं। तदेव इदानीं प्रकारान्तरेण पुनः साध्यते।
मूले तत्र च व्याख्यानमेव पठामः। आत्मधर्मश्चेदहं प्रत्ययः किमयम् आत्मना अधिगम्यः उत तदंशेन इति विकल्प्य। यदि अहं प्रत्ययः आत्मधर्मः तर्हि किम् अयम् आत्मना अधिगम्यः उत तदंशेन इति विकल्पः तत्र विकल्प्यते। तत्र प्रथमः पक्षः अहं प्रत्ययः आत्मना एव अधिगम्यते इति। द्वितीयः पक्षः आत्मनः अंशेन अधिगम्यते इति। अहं प्रत्ययः आत्मनः अंशेन अधिगम्यते इति द्वितीयः पक्षः। सिद्धान्ती ब्रूते उभयतापि न संभवति इत्युच्यते इत्याह। उभयथापि न संभवति। अहं प्रत्ययः आत्मना अपि न अहं प्रत्ययः यदि आत्मधर्मः, अहं प्रत्ययः वस्तुतः आत्मना अधिगम्यते इत्येतत् सत्यं, किन्तु यदि अहं प्रत्ययः आत्मधर्मः इति स्वीक्रियते तर्हि सः अहं प्रत्ययः, तादृशः अहं प्रत्ययः आत्मधर्मत्वेन परिकल्प्यमानः अहं प्रत्ययः आत्मना अधिगम्यते वा तदंशेन अधिगम्यते वा इति विकल्पः। उभयथापि न संभवति इत्युच्यते इत्याह। उभयथा अपि न संभवति इत्युक्ते आत्मना अपि आत्मनः धर्मभूतस्य अहं प्रत्ययस्य अधिगमो न संभवति, आत्मनः अंशेनापि तस्य अधिगमः न संभवति इत्येतत् उच्यते। तत्र च इति मूले तत्र च विकल्प्य दूषणाभिधानं। तत्र इत्युक्ते आत्मधर्मश्चेदहं प्रत्ययः तर्हि एवं सति विकल्प्य दूषणाभिधानं। विकल्प्य इत्युक्ते विकल्पद्वयम् उपस्थाप्य उभयोरपि विकल्पयोः दूषणमुच्यते, उभयोरपि पक्षयोः दूषणमुच्यते। तत्र च इति श्लोकः नात्मना न तदंशेन गुणस्वस्थोऽवगम्यते अभिन्नत्वात् समत्वाच्च निरंशत्वादकर्मतः इति। अत्र अन्वयः स्वस्थः गुणः इत्युक्ते स्वस्मिन् आत्मनि वर्तमानः गुणः, आत्मस्थः गुणः आत्मना न अवगम्यते, तदंशेन अपि न अवगम्यते। विरामः। तत्र हेतुः अभिन्नत्वात् समत्वात् निरंशत्वात् इति। अकर्मतः इति। तत्र हेतुः कुतः आत्मस्थः गुणः आत्मना नावगम्यते इति चेत् तत्र हेतुः अकर्मतः इति। वस्तुतः तत्र साक्षात् हेतुः अकर्मतः इति। आत्मनः धर्मः आत्मनः कर्म न भवति। कुतः कर्म न भवति इत्यत्र हेतवः उच्यन्ते। तत्रापि विकल्प्य अवगन्तव्यं भवति। यदि आत्मनः धर्मः आत्मना एव अवगम्यते इति प्रथमः पक्षः, सः प्रथमः पक्षः कुतो न भवति इति चेत्
अभिन्नत्वादिति। अभिन्नत्वात् आत्मनः धर्मः आत्मनः भिन्नो न भवति, आत्मनः अभिन्नः एव भवति, आत्मनः स्वरूपभूत एव भवति इति कृत्वा तत्र कर्तृकर्मभावः नोपपद्यते इति अभिन्नत्वादिति हेतुः। यदि द्वितीयः पक्षः स्वीक्रियते, आत्मनः अंशेन आत्मनः धर्मः अधिगम्यते इति, तदपि न साधु। कुतः? तत्रापि विकल्पद्वयं वक्तव्यं। प्रथमतः आत्मनः अंशं स्वीकृत्य उच्यते। यद्यपि आत्मनः अंशः अस्तीति स्वीक्रियते, आत्मनः अंशाः सन्तीति स्वीक्रियते, तथापि एकेन अंशेन अपरः अंशः न अवगन्तुं शक्यते। कुतः इति चेत् समत्वात्। तत्र हेतुः समत्वादिति। समत्वादिति आत्मनः अंशवत्वं स्वीकृत्योच्यते, अभ्युपेत्योच्यते। यद्यपि आत्मनः अंशाः अभ्युपगम्यन्ते, तथापि आत्मनः एकेन अंशेन आत्मनः अन्यः अंशः यः आत्मनः धर्मभूतो भवति, आत्मनः धर्मः इत्युक्ते आत्मनः एकः अंशः इति ज्ञायताम्। आत्मनः एकेन अंशेन आत्मनः अपरः अंशः न ज्ञातुं शक्यते। कुतः? समत्वात्। उभयोरपि समत्वं वर्तते। उभयोरपि आत्मनः अंशत्वात् उभयोरपि चैतन्यत्वं चेतनत्वं स्यात्। द्वावपि अंशौ चैतन्यम् एव स्यात्, चैतन्ये एव स्यात्, चैतन्यत्वं स्यात् उभयोरपि। तस्मात् एकं चैतन्यम् अपरं चैतन्यं कदाचित् न विषयीकरोति। चैतन्यं कं विषयीकरोति इति चेत् चैतन्यं जडं विषयीकरोति, न तु चैतन्यमेव। चैतन्यं कदाचित् चैतन्यान्तरं विषयीकर्तुं नार्हति। कुतः? चैतन्यं जडमेव विषयीकरोति इति नियमात्। तस्मात् समत्वात् यदि अंशः स्वीक्रियते अभ्युपगम्यते तर्हि समत्वादिति तस्य दूषणम्। यदि किन्तु वस्तुतः आत्मनः अंशाः एव न सन्ति तदेवोच्यते निरंशत्वादिति। निरंशत्वात् अंशवत्वाभ्युपगमं विहाय इदमुच्यते निरंशत्वादिति। आत्मनः निरंशत्वात् तस्मिन् एकस्मिन्नेव कर्तृत्वं कर्मत्वं च नोपपद्यते। तत्र व्याख्यानं स्वगतस्य गुणस्य स्वग्रहणम् अंतरेण स्वगतत्वेन ग्रहणायोगात्। तत्र यः प्रथमः हेतुरुक्तः, कः प्रथमः हेतुः? अभिन्नत्वादिति। आत्मनः धर्माः आत्मना एव न गृह्यते। कुतः? स्वगतस्य गुणस्य, आत्मनि यः गुणो वर्तते तस्य
ಸ್ವಗ್ರಹಣಂ ಅಂತರೇಣ ಗ್ರಹಣಾಯೋಗಾತ್ ಸ್ವಗತತ್ವೇನ ಗ್ರಹಣಾಯೋಗಾತ್ ಆತ್ಮನಿ ವರ್ತಮಾನಃ ಗುಣಃ ಯದಿ ಆತ್ಮಗತತ್ವೇನ ಗ್ರಾಹ್ಯಾಣಿ ತರ್ಹಿ ಆದೌ ಆತ್ಮನಃ ಗ್ರಹಣಂ ಭವೇತ್ ಆತ್ಮನಾ ಏವ ಆತ್ಮಾ ಆದೌ ಗೃಹ್ಯತೆ ಚೇತ್ ತರ್ಹಿ ಆತ್ಮನಃ ಗುಣಾಃ ಆತ್ಮಗತತ್ವೇನ ಗ್ರಹೀತುಂ ಶಕ್ಯಾಃ ಭವಂತಿ ಯಥಾ ಕಸ್ಮಿಂಶ್ಚಿದ್ ವರ್ತಮಾನಃ ಗುಣಃ ತದ್ಗುಣಿನಃ ಗ್ರಹಣಂ ಅಂತರೇಣ ತಸ್ಮಿನ್ನಸ್ತಿ ಇತಿ ಗ್ರಹೀತುಂ ನ ತಸ್ಮಿನ್ ಸಂತಿ ಏತೆ ಗುಣಾಃ ಇತಿ ಗ್ರಹೀತುಂ ನ ಶಕ್ಯತೆ ಯಥಾ ಪುಸ್ತಕಸ್ಥಃ ವರ್ಣಃ ಪುಸ್ತಕಸ್ಥಃ ರಕ್ತಿಮಾ ರಕ್ತವರ್ಣಃ ಪುಸ್ತಕಗ್ರಹಣಂ ವಿನಾ ಅಯಂ ರಕ್ತಿಮಾ ಪುಸ್ತಕಸ್ಥಃ ಇತಿ ಗ್ರಹೀತುಂ ನ ಶಕ್ಯತೆ ತಥೈವ ಆತ್ಮನಿ ವರ್ತಮಾನಃ ಗುಣಃ ಆತ್ಮಗ್ರಹಣಂ ವಿನಾ ಆತ್ಮಗುಣತ್ವೇನ ನ ಗ್ರಹಣಾರ್ಹಾ ಭವಂತಿ ಸ್ವಸ್ಯ ಚ ಸ್ವೇನ ಅಭಿನ್ನತ್ವಾದೇವ ಗ್ರಹಣಾನುಪಪತ್ತೇಃ ಸ್ವಸ್ಯ ಸ್ವೇನ ಗ್ರಹಣಂ ನ ಸಂಭವತಿ ಆತ್ಮನಃ ಆತ್ಮನಾ ಏವ ಗ್ರಹಣಂ ನ ಸಂಭವತಿ ಕುತಃ ಅಭಿನ್ನತ್ವಾತ್ ಸ್ವಸ್ಮಾತ್ ಸ್ವಸ್ಯ ಅಭಿನ್ನತ್ವಾತ್ ಸ್ವಸ್ಯ ಸ್ವೇನೈವ ಗ್ರಹಣಂ ನ ಸಂಭವತಿ ಏಕಸ್ಮಿನ್ನೇವ ಕರ್ಮಕರ್ತೃವಿರೋಧಾತ್ ಕರ್ಮಕರ್ತೃವ್ಯಾಘಾತಾತ್ ಇತ್ಯಭಿಪ್ರಾಯಃ ಸ್ವಾಂಶೇನಾಪಿ ಸ್ವಸ್ಯ ಆತ್ಮತ್ವಾದೇವ ಗ್ರಹಣಾಯೋಗಾತ್ ನಿರಂಶತ್ವಾದೇವ ಸ್ವಾಂಶೇನ ಸ್ವಸ್ಯ ಗ್ರಹಣಂ ಅಪಿ ವಕ್ತುಂ ಅಶಕ್ಯತ್ವಾಚ್ಚ ಏವಂ ಉಕ್ತನ್ಯಾಯೇನ ಆತ್ಮನಃ ಕರ್ಮತ್ವಾಭಾವಾತ್ ತದ್ಗತೋಪಿ ಗುಣಃ ನ ತೇನ ಗೃಹ್ಯತೆ ಇತ್ಯರ್ಥಃ ಏವಂ ಉಕ್ತನ್ಯಾಯೇನ ಆತ್ಮನಃ ಕರ್ಮತ್ವಾಭಾವಾತ್ ಆತ್ಮನಃ ಕರ್ಮತ್ವಂ ನಾಸ್ತಿ ತಸ್ಮಾತ್ ತದ್ಗತಃ ಅಪಿ ಗುಣಃ ಆತ್ಮಗತಃ ಗುಣಃ ಅಪಿ ತೇನ ಆತ್ಮನಾ ನ ಗೃಹ್ಯತೆ ತಸ್ಮಾತ್ ಯದಿ ಅಹಂ ಪ್ರತ್ಯಯಃ ಗೃಹ್ಯತೆ ಆತ್ಮನಾ ಇತಿ ಚೇತ್ ಸಹ ಅಹಂ ಪ್ರತ್ಯಯಃ ಆತ್ಮಧರ್ಮಃ ಭವಿತುಂ ನಾರ್ಹತಿ ಅನಾತ್ಮನಃ ಅಂತಃಕರಣಸ್ಯೈವ ಧರ್ಮಃ ಭವಿತುಮರ್ಹತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಇದಾನೀಂ ಸ್ಥಾಪಯಾಮಃ. ಓಂ ಪೂರ್ಣಮದಃ ಪೂರ್ಣಮಿದಂ ಪೂರ್ಣಾತ್ ಪೂರ್ಣಮುದಚ್ಯತೆ ಪೂರ್ಣಸ್ಯ ಪೂರ್ಣಮಾದಾಯ ಪೂರ್ಣಮೇವಾವಶಿಷ್ಯತೆ. ಓಂ ಶಾಂತಿಃ ಶಾಂತಿಃ ಶಾಂತಿಃ.